हरिः ॐ भूः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्यव उतोत एकवे नमः बाहुभ्यामुतते नमः जाते रुद्रशिवा तनोरघोरा पापकाशिनि तया नस्तन्वाशन्तमया गिरिशन्ताभिचाकशेः यामिखं गिरिशन्तहस्ते बिभर्घ्यस्तवे शिवाङ्गिरित्रतां कुरु माहिघोषेः पुरुखं जगद शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा नः सर्वमि जगद यक्ष्मद्भो सोमना असत अद्य वोचदधिवक्ता प्रथमो दैव्यो भिखक अहेश्च सर्वान् जम्भयन् सर्वाश्च जातो धान्यो धराचेः परासुव असौ जस्ताम्रो अरुण उत बभ्रोः सुमङ्गलः ये चैलघो रुद्र अभितो दिक्षु श्रिताः सहस्रशो वैखा गुहेड ईमहे असौ जो वसर्पति नीलग्रीवो विलोहितः उतैनङ्गोपा अदृशन्नदृशन्नोदहार्जः सदृष्टो मृणयातेन नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयो राज्ञोर्जाम जाश्च ते हस्त एकवः परादा भगवो वप विजन्धनो कपर्दिनो विशल्यो बाणवा उत अनेशन्नस्य जा एकव आभुरस्य निखं गदिः जातेः त्रम्मे दुष्टमहस्ते बभूवते धनुः तयास्मन्विश्वतस्त्वमयक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तो विश्वतः अथो ज एकोधिस्तवारे अस्मन्निधेहितम् अवतत्यधनुष्वद्भुं सहस्राक्षशते खुदे निषेर्जशल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधायाना तदाय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मान उक्षन्तमुतमान उक्षितं मानो वधेः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्ररेणिकः मानस्तोकेतनये मान आयुकिमानो गोखुमानो अश्वेखुरेरेखः मानो वीरान् रुद्रभामिनो बधीरे हविक्मन्तः सदमित्वा हवामहे नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय त्विखेमदे पथीनां पतये नमो नमो हरिकेशायोपवेतिने पुष्टानां पतये नमो नमो। लोषाय व्याधिनेन्नानां पातये नमो नमो भवस्य हेत्यै जगतां पातये नमो नमो रुद्रायाततायिने क्षेत्राणां पतये नमो नमः सोताय अन्त्यै वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नम उच्चैर्घोषायाक्रन्दयते पत्तीनां पतये नमः नमः कृत्स्नाय तया धावते सत्त्वनां पतये नमो नमः सहमानाय निर्व्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिण एकोधिमते तस्कराणां पतये नमो नमः श्रीकायभ्यो जिगाघोषद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्तञ्चारद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलञ्चानां पतये नमो नम एकोमद्भ्यो धन्वायभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो षद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शयानेभ्यः आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो श्वपतिभ्यश्च वो नमो नम आव्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिभुवतेभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः सङ्गृहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जिष्ठेभ्यश्च वो नमो नमः श्वनेभ्यो मृगायोभ्यश्च वो नमः नमः श्वभ्यः श्वपतिभ्यश्च वो नमो नमो भवाय। च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्पकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेढुष्टमाय चेकुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिकीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नमः आशवे चाधिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्मन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जघन्याय च बुध्न्याय च नमः सोऽभ्याय च प्रतिसज्जाय च नमो जाम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्जाय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुखेणाय च सुरथाय च नमः शूराय चावभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च परोधिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमृषाय च नमो निखङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैषन्ताय च नमः कोप्याय च भट्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वरेख्याय च वरेख्याय च नमो वाक्याय च रेग्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय चारुणाय च नमः शङ्भवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पाजाय च वार्जाय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्याय च कुल्याय च नमः क्षत्र्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः किग्घोषिलाय च क्षयणाय च। नाम कपर्दिने च पौलस्ताये च नाम हिरण्याय च प्रपथ्याय च नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदजाय च निवेद्याय च नमः काट्याय च गौहरेष्ठाय च नमः शुक्याय च हरित्याय च नमः पाघुसुव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णशदाय च नमः उद्गुरमाणाय च विघ्नते च नमः आखिदते च प्रखिदते च नमः इखुकृद्भ्यो धनुकृद्भ्यश्च वो नमो नमो वहकिरिकेभ्यो देवानां गोहृदयेभ्यो नमो विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः आनिरेहतेभ्यः रापे अन्धसस्पते दरिद्रनीललोहित आसां प्रजानां मेघां पशूनां माभिर्मा रोङ्गोचनः किञ्चना ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मते यथा शमसद्विपदे चतुःपदे विश्वं पुष्टङ्ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवातनोः शिवा विश्वाः भेखजे शिवारुतस्य भेखजे तया नो मृडजीवसे परिणो रुद्रस्य हे तिर्वृणक्तो पारित्वे कस्य दुर्मतिरगायो अवस्थिरा मघवद्भ्यस्तनुत्वमेढ्वस्तो कायतनयाय मृड मेढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृतं वसान आचर पिनाकं बिभ्रदागहे विकिरिद्रविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगो हेतयोन्यमस्मन्निव पन्तु ताः सहस्राणि सहस्रशो बाहुस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि असङ्ख्याता सहस्राणि जय रुद्रा अधिभूम्यां ते खाघुसहस्रयोजनेव धन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि ते खाघुसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठ देवघो रुद्रा उपसृताः ते खाघुसहस्रयोजनेव धन्वानि तन्मसि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः ते खाघुसहस्रयोजनेव धन्वानि तन्मसि जे वृक्षे कोशपिञ्जरा नीलग्रीवा विलोहिताः ते खाघुसहस्रयोजनेव धन्वानि तन्मसि जे भूतानामधिपतयो विशिखासः कपर्दिनः ते खाघुसहस्रयोजनेव धन्वानि तन्मसि। जे पथां पथि रक्षय एलभृदा आजुर्जुदः एकाघुसहस्रयोजने वधन्वानि तन्वसि जे तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिनाः एकाघुसहस्रयोजने वधन्वानि तन्वसि जन्ये खुविद्यन्ते पात्रे खुपिबतो जनान्न तेखाघुसहस्रयोजने वधन्वानि तन्वसि ज एतावन्तश्च भूय घोषश्च देशो रुद्रावितस्थिरे तेखाघुसहस्रयोजने वधन्वानि तन्वसि नमोऽस्तु रुद्रेभ्यो जे दिविजे खं वरिखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेन्तरिक्षे जेखां वात इखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमे खाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जे खमन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्विक्मो जश्चनो द्वेष्टितमे काञ्जम्भे दद्मः। ॐ।